राम राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्बोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन् असाध्यं तव किं वद, रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं, प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम्, पराशरात्मजं वन्दे शुकतातन्तपोनिधिम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं, सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि, आसीनमम्बुदश्याममायताक्षमलङ्कृतम्, चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम्, रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः, भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी, श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु। वो नम इति। श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। वो नम इति। आर्ता विषण्णाः शिथिलाश्च भीताः, घोरेषु च व्याधिषु वर्तमानाः,
संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति. Ram Ram Ram. Welcome to all of you for today's class of Learn to Chant Vishnu Sahasranama Stotram. As we had announced in our previous classes, in terms of learning the new shlokas, this will be our last class in terms of the with connection to this course. This course of Vishnu, learning to chant Vishnu Sahasranama Stotram batch 3. Today will be the last class. There are few additional concluding shlokas are there that we will learn today. Before I forget, I would also want to kind of let all of you know that on Friday, day after tomorrow, is Vaikunta Ekadashi. Definitely a day where to be fully spent in the Namasmaran of Bhagavan. So we will start the day on Friday 6 a.m. to 7 a.m. IST. In the morning 6 o'clock to 7 o'clock, we will chant complete Vishnu Sahasranama starting from Shuklambaradaram till Kayena Vacha, and then also including the additional concluding shlokas. So we will chant entire Vishnu Sahasranama Stotram on that day between 6 a.m. to 7 a.m. You will get either you would have already got an email or you will get an email tomorrow with the link to join. It will not be this link, it will be a different link. You will get an email to join. Please join and all of us can chant together. So we'll chant and like always in the class always you can chant along while you are on mute. So please join the Nama Japa Yajna that we do on Vishnu Sahasranama on the auspicious Vaikunta Ekadashi day, that is on Friday. So I remind, so the timings is 6 a.m. to 7 a.m. India time. So accordingly, people, if there are people from other countries, please you can calculate accordingly. So that will be the time that we will chant. With that, we will go to the last few shlokas. Guess we had learnt 1, 2, 3, 4 shlokas. We will chant that and then we will continue with the other shlokas. Shivani. Om Apadamapahartaram. ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां भीतिनाशनम् द्विषतां कालदण्डन्तम् रामचन्द्रं नमाम्यहम् नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः. Okay, I guess we had learnt it till here. From the next shloka, we will learn now. Agratah prushthataschaiva. अग्रतः पृष्ठतश्चैव अग्रतः पृष्ठतश्चैव
पार्श्वतश्च महाबलौ पार्श्वतश्च महाबलौ पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ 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 रक्षेतां रामलक्ष्मणौ रक्षेतां रामलक्ष्मणौ रक्षेतां रामलक्ष्मणौ अग्रतः पृष्ठतः च चैव पृष्ठतः ठ महाप्राण अग्रतः पृष्ठतश्चैव दिस इज शकार श्चैव अग्रतः पृष्ठतश्चैव पार्श्वतश्च पा रेफा रकार श्व श and va पार्श्व त श च so all letters should be very clearly pronounced पार्श्वतश्च महाबलौ आकर्ण पूर्ण पू दीर्घ पूर्ण धन्वानौ ध महाप्राण आकर्ण पूर्ण धन्वानौ रक्षेतां राम लक्ष्मणौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची खड्गी सन्नद्धः कवची खड्गी सन्नद्धः कवची खड्गी चापबाणधरो युवा चापबाणधरो युवा चापबाणधरो युवा गच्छन्ममाग्रतो नित्यम् गच्छन्ममाग्रतो नित्यम् गच्छन्ममाग्रतो नित्यम् रामः पातु स लक्ष्मणः रामः पातु स लक्ष्मणः रामः पातु स लक्ष्मणः सन्नद्धः ध महाप्राण कवची सन्नद्धः कवची ची दीर्घ ईकार कवची खड्गी ख अगेन महाप्राण गी ईकार अगेन खड्गी चाप बाण धरो ध महाप्राण चाप बाण धरो युवा गच्छन् च महाप्राण ममाग्रतो नित्यं रामः पातु रामः पातु
Salakshmanah. Sannadhah kavachi khadgi चापबाणधरो युवा. सन्नद्धः कवची खड्गे चापबाणधरो युवा सन्नद्धः कवची खड्गे चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः. गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः सन्नद्धः कवची खड्गी चापबाणधरो युवा. गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः. सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः अच्युतानन्त गोविन्द नामोच्चारण भेषजात्. अच्युतानन्त गोविन्द नामोच्चारण भेषजात् अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः. नश्यन्ति सकला रोगाः नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम्. सत्यं सत्यं वदाम्यहम् सत्यं सत्यं वदाम्यहम् अच्युत अनंत गोविंद नाम उच्चारण भेषजात. Bha is Mahaprana, भेषजात. This is one single word, so try to chant in one breath. Achyutananta Govinda Namocharana Bheshajat. Some people split at Achyutananta Govinda Namocharana Bheshajat. But my suggestion is that we this is, as since it is one single word, chant together. Achyutananta Govinda Namocharana Bheshajat नश्यन्ति सकला रोगाः. सत्यं सत्यं वदाम्यहं. सत्यं सत्यं वदाम्यहं. Since anuswara followed by vakara. सत्यं वदाम्यहम्. अच्युतानन्त गोविन्द नामोच्चारण भेषजात्. अच्युतानन्त गोविन्द नामोच्चारण भेषजात् अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः. सत्यं सत्यं वदाम्यहम्. नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् Many people while chanting the shloka, they say Achyutananta. It is not cha and cha. It is half cha and you achu. Yakara is there.
So when chanting, should be very clearly heard. It is Achyutananta. It is not Achyutananta. अच्युतानंत गोविंद नामोच्चारण भेषजात नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यं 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 पुनः सत्यं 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 पुनः सत्यम् उद्धृत्य भुजमुच्यते उद्धृत्य भुजमुच्यते उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति वेदाच्छास्त्रं परन्नास्ति वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् न दैवं केशवात् परम् न दैवं केशवात् परम् सत्यं सत्यं पुनः सत्यं पुनः सत्यं पुनः सत्यं उद्धृत्य half the and mahaprana dha dra uddhritya bhujamuchyate bha mahaprana bhujamuchyate again it is cha and ya muchyate vedachastram veda half cha alpa prana and mahaprana cha chastram vedat shastram vedachastram satra tra वेदाच्छास्त्रं परं नास्ति परन्नास्ति न दैवं केशवात् दैवं केशवात् परं न दैवं केशवात् परं सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति
न दैवं केशवात् परम्। शरीरे जर्जरीभूते शरीरे जर्जरीभूते शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे व्याधिग्रस्ते कलेवरे व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयम् औषधं जाह्नवीतोऽयम् औषधं जाह्नवीतोऽयम् वैद्यो नारायणो हरिः वैद्यो नारायणो हरिः वैद्यो नारायणो हरिः शरीरे जर्जरीभूते री इज ईकार दीर्घ भूते भा महाप्राण ऊकार दीर्घ अगेन जर्जरीभूते व्याधिग्रस्ते ध महाप्राण व्याधिग्रस्ते कलेवरे औषधम ध महाप्राण अगेन औषधम जाह्नवी तोयम औषधं जाह्नवी तोयम च च झ जन्या comes औषधं जाह्नवी तोयम वैद्यो नारायणो हरिः हरिः after ri it is visarga शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवी तोयम वैद्यो नारायणो हरिः औषधं जाह्नवीतोऽयम् वैद्यो नारायणो हरिः औषधं जाह्नवीतोऽयम् वैद्यो नारायणो हरिः शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवी तोयम वैद्यो नारायणो हरिः शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयम् वैद्यो नारायणो हरिः शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयम् वैद्यो नारायणो हरिः आलोड्य सर्वशास्त्राणि आलोड्य सर्वशास्त्राणि आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः विचार्य च पुनः पुनः विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नम् इदमेकं सुनिष्पन्नम् इदमेकं सुनिष्पन्नम् ध्येयो नारायणो हरिः ध्येयो नारायणो हरिः
ध्येयो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः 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 विसर्ग फॉलोड बाय पकार पुनः पुनः इदमेकं सुनिष्पन्नं शकार सुनिष्पन्नं there are two nakaras there सुनिष्पन्नं ध्येयो ध महाप्राण ध्येयो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः यदक्षरपदभ्रष्टम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् मात्राहीनं तु यद्भवेत् मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव तत्सर्वं क्षम्यतां देव तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते नारायण नमोऽस्तु ते नारायण नमोऽस्तु ते यदक्षर पदभ्रष्टं भामः प्रण रकार भ्र पदभ्रष्टं मात्राहीनं तु यत् भवेत् यद्भवेत् भामः प्रण यद्भवेत् तत् सर्वं क्षम्यतां सर्वं क्षम्यतां देव क्षम्यतां देव तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते
यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। तत्र नारायण नमोऽस्तु ते इति श्रूयते किञ्चित्। नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि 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 पदपादाक्षराणि च पदपादाक्षराणि च पदपादाक्षराणि च न्यूनानि चातिरिक्तानि न्यूनानि चातिरिक्तानि न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। क्षमस्व पुरुषोत्तम। क्षमस्व पुरुषोत्तम। विसर्ग बिंदु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क अंत चातिरिक्तानि क्षमस्व पुरुषोत्तम। क्षमस्व स अंड क्षमस्व पुरुषोत्तम। विसर्ग बिंदु मात्राणि पदपादाक्षराणि च विसर्गबिन्दुमात्राणि पदपादाक्षराणि च विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। विसर्ग बिंदु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। श्रीवासुदेवार्पणमस्तु। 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 ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं
भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारम् भीतानां भीतिनाशनम् द्विषताङ्कालदण्डन्तम् रामचन्द्रं नमाम्यहम् नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परन्नास्ति न दैवं केशवात् परम् शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम श्रीवासुदेवार्पणमस्तु राम राम राम. So with this we end this course of learning to chant Vishnu Sahasranama Stotram. Once again, thanks to all of you for joining this course. All of you have been very sincere. I don't want to say learners, but travelers in this journey of learning to chant Vishnu Sahasranama Stotram, because I also learnt. I'm sure Shivani also learnt. Both of us also learnt in this journey. Thanks for giving us this opportunity of learning together, of learning to chant Vishnu Sahasranama Stotram. Special thanks to, again, many of you have already told, special thanks to Shivani for being such a nice Anucharana person, for being a co-panelist with me and helping me to run the class, without which definitely it wouldn't have been possible. I'm sure all of you agree with it. Dhanyavadaha Bhagini. That is second. Third, definitely I thank Vyoma for giving us this opportunity and also a platform to
to learn to chant or to travel in this journey of Vishnu Sahasranama Stotram. As all of you know, this is the third time that we are doing this journey. My sincere thanks to everyone in Vyoma. There are many people who have not been in the front end seeing on the screen, but there are a lot of work that have been gone in terms of preparing these slides, putting the meanings, doing the research on the meanings, putting it, scheduling the call, scheduling the Zoom meetings, etc. There's so much of effort that has gone. Um, I definitely want to thank every one of them who has been involved in making this journey successful. But I also want to say at this point of time that this is just the beginning of the journey. We have just started the journey. How do we continue the journey is by doing the Parayanam every day. Every day keep doing the Parayanam. It in the beginning it might take 60 minutes, then it will come to 40 minutes, 30 minutes, 20 minutes, depending on how efficiently you're able to do. But do not leave. Vishnu Sahasranama Parayanam is like the way we breathe every day, like the way we drink water every day. It is like the way we eat food every day. Vishnu Sahasranama should be like our part of everyday life. Every day we should be doing the Parayanam of Vishnu Sahasranama Stotram. Please continue. That is the journey that we have started, and we will continue it. And when you feel that you are comfortable, also teach maybe a couple of people or encourage more people to learn. I'm sure if there are other more people who are interested, you can encourage them to join learn this journey by maybe they can watch the videos that are there either on YouTube, or they can join the class and see the recorded videos which are uploaded on the learning page. They can Each and every class is uploaded there, so they can learn by visiting those. You can also continue to visit the YouTube links or on the homepage. Please keep visiting wherever you have doubt. Please go back to that class, visit that, learn from there, or chant along with it. It will be so that all of us make ourselves more perfection in terms of doing the right pronunciation of the shlokas. With that, I would like to end. I guess there are a few questions. There were some questions on where can we find the text, etc. It is definitely there on the home page, on the learning page of Vishnu Sahasranama Stotram in different languages. So all of you can definitely look into download there. It will still be accessible, so all of you can definitely look into it. I'll just see if there are any other questions. Devatam or Daivam in sloka number 8. हाँ औषधम जाह्नवी तोयम श्लोका नंबर 8. हाँ वेदाच्छास्त्रम परम नास्ति न दैवम केशवात् परम. न दैवम केशवात् परम. Daivam only. Na Daivam Keshavat Param. The PDF says Na Daivam. It is Na Daivam only. Na Devaha, Na Daivam. Both are grammatically may be correct, but we have learned it as Na Daivam Keshavat Param. So we will learn it as Na Daivam Keshavat Param. Okay, it looks like there are some errors. I will try to correct. I've read these questions. I will correct that. There's also one more, like we announced in the last class. The assessment will be on February 1st and 2nd. Yes, that's a Saturday and Sunday. Please register. You will get an email. I don't think it is sent yet. You will get an email to register for the for the assessment. As I said, you should look at the assessment as more as samarpanam to Bhagavan. Whatever we have learnt in last 30 plus classes, we would let's do the samarpanam to Bhagavan. So with that context, all of you please register. There will be either Kanthapata or Parayanam. So if you have memorized all the shlokas, you can give your name for Kanthapatam or Parayanam, either of it. But please do participate in the assessment also. It will be on 1st and 2nd. You will get more details will be followed there.
With that, Dhanyavadaha once again. Please join all. There are many other courses. Please continue your journey. For some of you who would have started your journey with Vyoma through this Vishnu Sahasranama Stotram, please continue your journey with many other courses, learning many other shlokas in this wealth. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः Ram Ram Ram. Let's all meet on Friday with 6 a.m. with the Parayana, with the chanting on Vaikuntha Ekadashi day, and let's meet again on 1st or 2nd for the assessment. Ram Ram Ram.